वराहपुराणम् द्वितीयोऽध्यायः सृष्टिस्थितियुगादिमाहात्म्यम् पुराणलक्षणम् तत्रादौ सर्गः संक्षेप्येन अतः सृष्टिम् विस्तरेण वदेति मही प्रश्नः सात्विकसृष्टिः तमो मोह महामोह तामिश्रान्धतामिश्राख्या पञ्चपर्वा विद्योत्पत्तिः अश्वादितिर्यक्स्रोतस्सर्गः देवाद्यूर्ध्वस्रोतस्सर्गः मनुष्याद्यर्वाक्स्रोतस्सर्गः पुनः षट्सर्गनामानि अथ स्थितिः तत्रादौ रुद्रसनकादिमरीच्याद्युत्पत्तिः दक्षकन्याभ्यो देवदानवगन्धर्वोरगपक्षिणामुत्पत्तिः रुद्रसर्गः एकादश रुद्रसमुद्भवः युगमाहात्म्यम् स्वायम्भुवात्मज प्रियव्रत सदसि नारदागमनम् नारदावलोकिताश्चर्यनिरूपणम् तत्र कन्यारूपसावित्रीदर्शनम् नारदाय सावित्री कृतम् वेदादीनाम् दानम् सोत उवाच ततस्तुष्टो हरिर्भक्त्या धरण्यात्मशरीरगाम् मायाम् प्रकाश्यते नैव स्थितो वाराहमूर्तिना जगाद किं ते सुश्रोणे प्रश्नमेनम् सुदुर्लभम् कथयामि पुराणस्य विषयं सर्वशास्त्रतः पुराणानां हि सर्वेषाम् अयं साधारणस्मृतः श्लोकं धरणि निश्चित्य निःशेषं त्वं पुनः शृणु श्रीवराह उवाच सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानोचरितं चैव पुराणं पञ्चलक्षणम् आदिसर्गमहं तावत् कथयामि वरानने यस्मादारभ्य देवानां राज्ञां परितमेव च ज्ञायते चतुरंशश्च परमात्मा सनातनः आदावहं व्योम महत्ततोऽणुं रेखैव मत्तप्रबभूव बुद्धिः त्रिधातु सा सत्त्वरजस्तमोभिः पृथक् पृथक् तत्त्वरूपैरुपेता तस्मिन् स्त्रिकेऽहं तमसो महान् सदोच्यते सर्वविदां प्रधानः उतस्मादपि क्षेत्रविदुर्जितोऽभूत् बभूव बुद्धिस्तु ततो बभूव तस्मात् तेभ्यो श्रवणादिहेतव ततो क्षमाला जगतो व्यवस्थिता भूतैर्गतैरेव च पिण्डमूर्तेर्मया भद्रे विहिता त्वात्मनैव शून्यं त्वासि तत्र शब्दस्तुकं च तस्मात् वायुस्तत एवानुतेजः तस्मादापस्तत एवानुदेवी मया सृष्टा भवति भूतधात्री योगे पृथिव्या जलवत्ततोऽपि सबुद्बुदं कललं तुण्डमेव
तस्मिन् प्रवृत्ते द्विगते हमासि आपो मयश्चात्मनात्मानमादौ सृष्ट्वा नारास्ता अतो तत्र चाहम् येन स्यान्मे नाम नारायणेति कल्पे कल्पे तत्र संयामि भूयः सुप्तस्य मे नाभिजस्याद्यताद्यः एवं भूतस्य मे देवे नाभिपद्मे चतुर्मुखः उत्तस्तौ स मया प्रोक्तः प्रजा सृज महामते एवमुक्त्वा तिरोभावं गतोऽहं सोऽपि चिन्तयन् आस्ते यावज्जगद्धात्रे नाद्य गच्छत किञ्चन तावत्तस्य महारोषो ब्रह्मणो व्यक्तजन्मनः सम्भूयतेन बालस्यात् अङ्के रोषात्मसम्भवः यो रुदन्वारितस्तेन ब्रह्मणा व्यक्तमूर्तिना ब्रवीति नाम मे देहे तस्य रुद्रेति तो सदौ ब्रवीति नाम मे देहे तस्य रुद्रेति सो ददौ सोक्तित्तेन सृजस्वेते प्रोक्तलोकमिमं शुभे अशक्त सोत सलिले मम ज तपसे धृतः तस्मिन् सलिलमग्ने तु पुनरन्यं प्रजापतिम् ब्रह्मा ससर्ज भूतेषु दक्षिणाङ्गुष्टतो वरम् वामे चैव तताङ्गुष्टे तस्य पत्नीमथासृजत् स तस्यां जनयामास मनुं स्वायम्भुवं प्रभुः तस्मात् सम्भाविता सृष्टिः प्रजानां ब्रह्मणा पुरा धरण्युवाच विस्तरेण ममाचक्ष्व आदिसर्गं सुरेश्वर ब्रह्मा नारायणाख्योऽयं कल्पाधौ चाभवद्यथा श्रीभगवानुवाच ससर्ज सर्वभूतानि यथा नारायणात्मकः कथ्यमानं मया देवी तदशेषं क्षिते शृणु गतकल्पावसाने तु निशिसुप्तोत्थितशुभे तत्त्वोद्रिक्तस्तता ब्रह्मा शून्यं लोकमवैक्षत नारायण परोचिन्त्यः पराणामपि पूर्वजः ब्रह्मस्वरूपी भगवान् अनादि सर्वसम्भवः इदं चोदाहरन्त्यत्र श्लोकं नारायणं प्रति ब्रह्मस्वरूपिणं देवं जगत् प्रभवाप्ययम् आपो नारायिति प्रोक्ता आपो वै नरसूनवः अयनं तस्य तापूर्वं तेन नारायण स्मृतः सृष्टिं चिन्तयतस्तस्य कल्पादिषु यथा पुरा अबुद्धिपूर्वकस्तस्य प्रादुर्भूतस्तमोमयः तमो मोह महामोहस्तामिस्त्रो ह्यन्धसंज्ञितः अविद्या पञ्चपर्वेषा प्रादुर्भूता महात्मनः
पञ्चधावस्थितः सर्गो ध्यायतो प्रतिबोधवान् बहिरन्तो प्रकाशश्च संमृतात्मा नगात्मकः सम्मुख्यसर्गो विज्ञेयः सर्गविद्भिर्विचक्षणैः पुनरन्यदभूतस्य ध्यातसर्गमुत्तमम् पुनरन्यदभूतस्य ध्यायथ सर्गमुत्तमम् तिर्यक्श्रोतस्तु वै यस्मात् तिर्यक्श्रोतस्तु वै स्मृतः पश्वादयस्ते विख्याता उत्पत्तग्राहिणस्तु ते समाप्यसाधकं मत्वा तिर्यक्श्रोतं चतुर्मुखः ऊर्ध्वस्रोतस्त्रिधायस्तु सात्विको धर्मवर्तनः ततोर्ध्वचारिणो देवाः सर्वगर्भसमुद्भवा ततोर्ध्वचारिणो देवाः सर्वगर्भसमुद्भवाः ते सुखप्रीते बहुला बहिरन्तस्त्वनावृताः तस्मिन् सर्गे भवत्प्रीतिर्निष्पद्यन्ते प्रजास्तदा तदा सृष्ट्वान्य सर्गं तु तदा दध्यो प्रजापतिः असाधकांस्तु तान् मत्वा मुख्यसर्गादि सम्भवान् ततः स चिन्तयामास अर्वाक्स्रोतस्तु स प्रभुः अर्वाक्स्रोतसि चोत्पन्ना मनुष्या साधकमताः ते च प्रकाशबहुलास्तमोद्रिक्ता रजोधिकाः तस्मात् दुःखबहुला भूयो भूयश्च कारिणः एत्येते कथिता सर्गाः षडेते सुभागे तव प्रथमो महत सर्गस्तन्मात्राणि द्वितीयकः वैकारिकस्तृतीयस्तु सर्गश्चैन्द्रियकस्मृतः इत्येष प्राकृतसर्गः सम्भूतो बुद्धिपूर्वकः मुख्यसर्गश्चतुर्थस्तु मुख्या वै स्थावरा स्मृताः तिर्यक्श्रोतश्च यः प्रोक्तस्तैर्यक्श्रोतस उच्यते ततोर्ध्वस्रोतसां श्रेष्ठः सप्तमः स तु मानवः अष्टमोऽनुग्रहः सर्गः सात्विकस्तामसश्च सः पञ्चैते वैकृता सर्गाः प्राकृतास्तु त्रयस्मृताः प्राकृतो वैकृतश्चैव कौमारो नवमस्मृतः इत्येते वै समाख्याता नवसर्गा प्रजापतेः प्राकृता वैकृताश्चैव जगतो मूलहेतवः इत्येते कथिता सर्गाः किमन्यच्छ्रोतुमिच्छसि धरण्युवाच नवदा सृष्टेरुत्पन्ना ब्रह्मणो व्यक्तजन्मनः कथं सा ववृधे देव एतन्मे कथयाच्युत श्रीवराह उवाच प्रथमं ब्रह्मणा सृष्टा रुद्राद्यास्तु तपोधनाः सनकादयस्ततः सृष्टा मरीचादय एव च मरीचिरत्रिश्च तथा अङ्गिरा पुलः क्रतुः
पुलस्त्यश्च महातेजाः प्रचेता भृगुरेव च नारदो दशमश्चैव वसिष्ठश्च महातपाः सनकादयो निवृत्त्याख्येतेन धर्मे प्रयोजिताः प्रवृत्त्याख्ये मरीच्याद्या मुक्त्वैकं नारदं मुनिम् योऽसौ प्रजापतिस्त्वाद्यो दक्षिणाङ्गुष्टसम्भवः तस्यादौ तत्र वंशेन जगदेतच्चराचरम् देवाश्च दानवाश्चैव गन्धर्वोरगपक्षिणः सर्वे दक्षस्य कन्यासो जाता परमधार्मिकाः योऽसौ रुद्रेति विख्यातः पुत्रक्रोधसमुद्भवः भ्रुकुटे कुटिलात्तस्य ललाटात् परमेष्टिनः अर्धनारी नरवपुः प्रचण्डो ते भयङ्करः विभजात्मानमित्युक्तो ब्रह्मणान्तर्दधे पुनः ततोक्तोऽसौ द्विधा स्त्रीत्वं पुरुषत्वं चकारसः बिभेदे पुरुषत्वं च दशधा चैकधा च सः ततस्त्वेकादशख्याता रुद्रा ब्रह्मः समुद्भवाः अयमुद्देशत प्रोक्तो रुद्रसर्गो मया नगे इदानीं युगमाहात्म्यं कथयामि समासतः कृतं त्रेता द्वापरश्च कलिश्चेति चतुर्युगम् एतस्मिन् ये महासत्त्वा राजानो भूरि दक्षिणाः देवासुराश्च यं चक्रोर्धर्मं कर्म च तच्छृणु आसीत् प्रथमकल्पे तु मनुस्वायम्भुवः पुरा तस्य पुत्रद्वयं जज्ञे अतिमानुषचेष्टितम् प्रियव्रतोत्तानपादनामानं धर्मवत्सलम् तत्र प्रियव्रतो राजा महायज्ज्वा तपोबलः सच्चेष्ट्वा विविधैर्यज्ञैर्विपुलैर्भूरि दक्षिणैः सप्तद्वीपेषु संस्थाप्य भरतादीन् सुतान् निजान् स्वयं विशालां वरदां गत्वा ते पे महत्तपः तस्मिन् स्थितस्य तपसि राज्ञो वै चक्रवर्तिनः उपेयान्नारदस्तत्र दिदृक्षुर्धर्मचारिणम् सदृष्ट्वा नारदं व्योम्ने ज्वलद्भास्कर तेजसम् अभ्युत्थानेन राजेन्द्र उत्तस्थौ हर्षितस्तदा तस्यासनं च पाद्यं च सम्यक् तस्य निवेद्य वै स्वागतादिभिरालापैः परस्परमवचोतम् स्वागतादिभिरालापैः परस्परमवोचताम् कथान्ते नारदं राजा पप्रच्छ ब्रह्मवादिनम् प्रियव्रत उवाच भगवन् किञ्चिदाश्चर्यम् एतस्मिन् कृतसञ्जिते योगे दृष्टं श्रुतं वापि तन्मे कथय नारद नारद उवाच आश्चर्यमेकं दृष्टं मे तच्छृणुष्व प्रियव्रत
ह्यस्तनेहनीराजेन्द्रश्वेताख्यं गतवानहम् द्वीपं तत्र सरोदृष्टं फुल्लपङ्कजमालिनम् सरसस्तस्य तीरे तु कुमारीं पृथुलोचनाम् दृष्ट्वाहं विस्मयापन्नस्तां कन्यामाय तीक्ष्णाम् पृष्टवानस्मि राजेन्द्र तदा मधुरभाषिणीम् कासे भद्रे कथं वासि किं वा कार्यमिह त्वया कर्तव्यं चारो सर्वाङ्गे तन्ममाचक्ष्व शोभने एवमुक्ता मया सा हि मां दृष्ट्वाणि मिशिक्षणा स्मृत्वा तूष्णीं स्थिता यावत् तावन्मे ज्ञानमुत्तमम् विस्मृतं सर्ववेदाश्च सर्वशास्त्राणि चैव योगशास्त्राणि शिक्षाश्च वेदानां स्मृतयस्तथा सर्वं दृष्ट्वैव मे राजन् कुमार्यापहृतं क्षणात् ततोऽहं विस्मयार्विष्टश्चिन्ताशोकसमन्वितः तामेव शरणं गत्वा यावत् पश्यामि पार्थिव तावद्दिव्य पुमांस्तस्याः शरीरे समदृश्यत तस्यापि पंसो हृदये त्वपरस्तस्य चोरसि अन्यो रक्तिक्षणश्रीमान् द्वादशादित्यसन्निभः एवं दृष्ट्वा पुमांसोऽत्र त्रयः कन्या शरीरगाः क्षणेन तत्र कन्यैका न तान् पश्यामि सुव्रत ततः पृष्टा मया देवी सा कुमारी कथं मम वेदा नष्टा ममाचक्ष्व भद्रे तन्नाशकारणम् कन्योवाच माताहं सर्ववेदानां सवित्री नाम नामतः मां न जानासि येन त्वं ततो वेदाहृतास्तव एवमुक्ते तया राजन् विस्मयेन तपोधन पृष्टा कयेते पुरुषा एतत् कथय शोभने कन्योवाच येष मच्छरीरस्तः सर्वाङ्गैश्चारु लोचनः येष ऋग्वेदनामातो देवो नारायण स्वयं वह्निभूतो दहत्याशो पापान्युच्चारनादनो एतस्य हृदये योऽयं दृष्ट आसीत् त्वयात्मजः सय्यजुर्वेदरूपेण स्थितो ब्रह्मा महाबलः तस्याप्युरसि संविष्टो य एष शुचिरुज्ज्वलः ससामवेदनामातो रुद्ररूपे व्यवस्थितः एष आदित्यवत्पापान् याशो नाशयते स्मृतः एते त्रयो महावेदा ब्रह्मन् देवस्त्रयस्मृताः एते वर्णा अकाराद्याः सवनान्यत्र वै द्विजः एते वर्णा अकाराद्याः सवनान्यत्र वै द्विज एतत् सर्वं समासेन कथितं ते द्विजोत्तम गृहाण वेदान् शस्त्राणि सर्वज्ञत्वं च नारद
एतस्मिन् वेदसरसि स्नानं कुरु महाव्रत कृते स्नानेन्यजन्मीयं येन स्मरसि सत्तम एवमुक्त्वा तिरोभावं गता कन्या नराधिप अहं तत्र कृतस्नानस्त्वां दिद्रुक्षुरिहागतः इति श्रीवराहपुराणे बहवच्छास्त्रे द्वितीयोऽध्यायः।